ఓం నమో వెంకటేశాయ. కళ్యాణోత్సవం కానీ పేరు నమోదు చేయించుకున్న గృహస్థులు మరియు ప్రత్యక్ష మాధ్యమంలో వీక్షిస్తున్న గృహస్థులు వారి వారి ఇష్టదైవాన్ని మనసులో స్మరించుకుంటూ ఇప్పుడు చెప్పేటటువంటి సంకల్పాన్ని తిరిగి చెప్పవలసిందిగా కోరుతున్నాం. శ్రీయకాంతాయ కళ్యాణ నిధయే నిధయేర్థినాం శ్రీవేంకట నివాసాయ శ్రీనివాసాయ తే నమః. హరి ఓం. శ్రీ గోవింద గోవింద గోవింద. అస్య శ్రీ భగవతో మహాపురుషస్య మహావిష్ణోః ఆజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయపరార్థే శ్వేతవరాహకల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భారతవర్షే భరతఖండే శకాబ్దే మేరోః దక్షిణే పార్శ్వే అస్మిన్ వర్తమానే వ్యావహారిక శ్రీ ఆదివరాహ క్షేత్రే వెంకటాచలే అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రియఃపతేః పురుషోత్తమస్య శ్రీభూమి నీలా సమేతస్య శ్రీ శ్రీనివాసస్వామినః కళ్యాణోత్సవం కర్మాంగం మమ. గృహస్థులు వారి యొక్క గోత్రాన్ని మనసులో స్మరించుకోండి. వారి పేరు, ధర్మపత్ని పేరు, కుటుంబ సభ్యుల పేర్లు, అందరి పేర్లు మనసులో స్మరించుకుంటూ వారి వారి కోరికల్ని, ప్రార్థనని స్వామివారికి విన్నవించుకోవాల్సింది.
सह कुटुंबानां सह परिवाराणां सह बांधवानां क्षेमस्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थम उत्तरोत्तर कैंकर्याणाम् अभिवृद्ध्यर्थम श्री श्रीनिवास स्वामी करुणा कटाक्ष वीक्षण परिपूर्ण सिद्ध्यर्थम लोकक्षेमार्थम कल्याणोत्सवम् आचार्य मुखेन अहं कारयिष्ये। सर्वं श्रीनिवासार्पणमस्तु। समस्त वेदार्थ विदे विकनसे नमः। प्रतिस्मृतिनिधि पूर्णं शास्त्रकल्लोल संकुलं विष्णुभक्तिदकं शुद्धं वन्दे श्रीविघ्नोर्णवं प्राणानायम्य। ओं भूः ओं भुवः ओं स्वः ओं माः ओं जनः ओं तपः ओं सत्यं ओं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। देवमापो ज्योतिरसां तं ब्रह्म भूर्भुवस्वरम् अस्यां शुभदोऽस्य भवतो नारायणस्य देवशोत्तमस्य श्रीभूनीलासमेतस्य श्री श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिलपरिदवेदस्ना सर्वावृत्तन्त्रविषुद्धत्तं शान्तत्थं स पुण्यावाचकर्म करिष्यन् आदौ निर्विघ्नेन विश्वक्सेनाराधनं तदङ्गपूर्वे करकाराधनं करिष्ये। ओं धारासप्तश्रमांशेषु सरत्सरित्सुपरिभूर्देषु अभोबृह्णन् परिपादेशे गृहां दत्तागं सर्गं शर्म इदमापस्ता शुतमा शान्ता शान्तमा शुभा शुतमा पोता पोतमा पुण्या पुण्यतमा मेध्या मेध्यतमा मृतां तरसाः पोता ब्रह्म पवित्रेण पोता सूर्य सरस्वती आपो वायुं सर्वं विश्वा भूतान्यापः प्राणावाप पशुवापो नमापो सम्राडापो विराडाप स्वराडाप छन्दागिष्यापो ज्योतिगिष्यापो योगिष्यापो सत्यमाप सर्वा देवतापो भूर्भुवस्वरापोम् अस्मिन् कुम्भेऽङ्गासरित्थनावाहयामि एते शतं वर्णे सहस्रं ज्ञाः पाठाविदाः पुरत्र तेभ्यः इन्द्रशताद्विष्णऋष्ये देवां चन्द्रमसः स्वस्य वरुणमावाहयामि प्रेयसमावाहयामि रक्तां भद्रमावाहयामि यादस्मृतिमावाहयामि वरुणाय नमः वरुणस्येदमासनं वरुणाय नमः इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाचमनं समर्पयामि यते प्लवदस्त्रत्र्याभरण उपवेदपुष्पगन्धदोपदीपालङ्कारार्थाः इमे अक्षताः सर्वोपचाराः सर्वतीर्थेरं पुण्यं पावनं सर्वकारणं विष्णुपादोद्धवं शुद्धं सर्वमङ्गलदायिन करिष्यमाणसकर्मणा निर्विघ्नसमाप्त्यर्थं विश्वक्सेनाराधनं करिष्ये। विश्वक्सेनं च दर्बाहं शङ्करचक्रसमन्वितं जयाब्धिं शृङ्गेतं पुष्पध्वाहनं पूर्वाषाढोद्भवन्त्यं दक्षिणां कुमर्चेत् आग्नेयोस्माद्दिदामेत्वाश्चेदात्तमेत्वात्सम्भोः वैराजन्ते सतन्निधत्तां प्रेक्ष्यां दिशाभुधानामनादि यां स्थान् दन्तान् दातु ओं भूः पद्माकरुण्डले विश्वक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि तत्तत्नीं सूत्रदीमावाहयामि वामेजमावाहयामि तत्तत्निश्चक्सेनस्येदमासनं विश्वक्सेनाय नमः इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाचमनं समर्पयामि सर्वोपचारार्थम् अक्षतान् समर्पयामि। विश्वक्सेन स्मृतो राजा भगवान् सर्वकर्मणा तस्मान्यानुभासेता कर्मणान् विघ्नशान्ते आरंभे कर्मणान् पुष्टे विज्ञानान् प्रसमाप्य कुर्यात् सूर्यवारस्य विश्वक्सेनस्य भोजनं भवद्भिरण्यधः पुण्यः पुण्याहं वाचयिष्ये।
ओं वाच्यतां शून्याहं करोमि कुरुष्वास्त प्रोक्षणमस्तु प्रजापति प्रेतां प्रेतां भगवान् प्रजापतिः शाम्यन्तु घोराणि शाम्यन्तु पापान् शाम्यन्त्वा इदेह शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापान् शाम्यन्त्वा इदेह शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापान् शाम्यन्त्वा इदेह शुभानि वर्धन्तां वर्धन्तां शुभानि ओं मतो देवाः वन्दनतो विष्णुचक्रमे पृथिव्या सप्तधामिः इदं विष्णुचक्रमे त्रयधानि देवतं समूढवत्सभागं सुरे त्रीणिपदाभिचक्रमे विष्णुगोपादाभ्यः ततो धर्माणि धारयन्ने विष्णोः कर्माणि वसुदेतोः वृतानि वसुषि इन्द्रस्य जसखा तद्विष्णोः परमं पदं सदा प्रसंसूरयः दिवि वचक्षुरातनं तद्विप्रासो वन्यवो जार्ध्रवागं दत्सविन्दते विष्णोर्यत्परमं पदं द्रविणोदा द्रविणशस्त्रस्य द्रविणोदा सरस्य प्रयंसते द्रविणोदा वीरवतिषण्णो द्रविणोधारास्ते दीर्घमायुः यत्पुण्यं नक्षत्रं तद्वत्करुविदोषं यदा वै सूर्यपदेति अथ नक्षत्रं नैति यावत् तत्र सूर्यो गच्छेति तदन्यं पश्येति तावत् गुरुजत्कार्ये स्यात् पुण्याः एव कुरुते ओं भूः अतिपुराक्तिष्ठायामस्यां श्रीनिवासस्वामिनो वैवाहिकोत्सर्माङ्गं स्थनिला प्रतिप्रश्ना सर्वोत्तन्त्रविशुद्धत्वं शान्तत्वं स पुण्यावाचर्मणि पुण्यां ब्रवन्तः ब्रवन्तु पुण्यां कर्मणोऽस्तु कर्मणा पुण्यां ब्रवन्तः ब्रवन्तु पुण्यां कर्मणोऽस्तु कर्मणा पुण्यां ब्रवन्तः ब्रवन्तु पुण्यां कर्मणोऽस्तु स्वस्ति इन्द्रोऽर्थस्वासनः पूषा शुवेदाः स्वस्ति नस्तार्क्षरिष्टेमि स्वस्तिना बृहस्पति ददातु ओं भूः अतिपुरोक्तिष्ठायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थनिलपरिवेशना सर्वोत्तन्त्रविशुद्धत्वं शान्तत्वं स पुण्यावाचर्मणि वृद्धिं ब्रवन्तः ब्रवन्तु कर्मरुद्धतां कर्मवृद्धिं ब्रवन्तः ब्रवन्तु कर्मरुद्धतां कर्मणवृद्धिं ब्रवन्तः ब्रवन्तु कर्मरुद्धतां वृद्धिः समृद्धिः पुण्या समृद्धिः आपोहिष्ठामि अभोस्तानोर्जेदादना महेरणाय चक्षुषे योपस्वतमार्धस्थस्य वादे तेनः उषतीर्यो मात्रः तस्मारङ्गमापोस्य क्षयाय जन्मतः आपो जने यथा जनः हिरण्यवर्णाश्च पावकायाः जातः कस्य भोजाः सुन्दरः अग्निया गर्भन्धद्रविरूपास्तान् आपस्सगुस्यो भवन्तु पवमानस्य वर्जिनः पवित्रेण विचर्षिणिः यः पोता समनात्मा पठन्तमा देवजनाः पठन्तमनवधिया पठन्तु विश्वायवः जातवेदः पवित्रपदे पवित्रेण वनाहिमा शुक्रेण देवदिद्यते अग्ने कृत्वा कृतकुम्रणु येन देवा पवित्रेण आत्मानं पणदेस्ता तेन सहस्रधारेण पावमान्यः पठन्तु मां प्राजापत्यं पवित्रं शतोद्यामुखं हिरण्मयं तेन ब्रह्मविदाभयं पूतं ब्रह्म पुनीमहे इन्द्रस्सुनीति सहमाप्नातु सोमस्वस्त्यावरणसमीक्षा यमो राजा प्रवणाभिप्नात्मा जातवेदामूर्जयन्त्वाप्नातु तच्छंयोरावृणीमहे गाते यज्ञाय गाते यज्ञमदे स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं च गातभीषणं शन्नोऽस्तद्पदेः शञ्चतुष्पदे ओं शान्तिः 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 प्राच्याहान्ति देवार्तुजा मार्जयन्तां दक्षिणाजान्ति श्मासाः पुत्रा मार्जयन्तां प्रदीच्याहान्ति शीघ्रः पशवः मार्जयन्तां उदीः चान्दिश्चापोषदेव वनस्पतिः मार्जयन्ताम् ऊर्ध्वाजाहामिति यज्ञः संवत्सरो यज्ञपतिर्मार्जयन्तामुदोदराद्रैर्नागेभ्यो मार्जयन्ताम् वास्तवस्पदे प्रजानि यस्मान् स्वावेशानि मीवो भवानः यत्यैमहे प्रजन्नाशस्वस्ने दत्तपदे शञ्चदुष्पदे वास्तवस्पदे सुग्मया सुंसदा ते सक्षिमि शरण्यागात्मत्या आवक्षयमुदय गेवृन्नो यूयं पातस्तस्तभिस्तदानः अमीवः वास्तवस्पदे विश्वारूपाण्याभिषन्ने प्रकाशसेवयेदनः अनोरणीयान् महतो महीयान् आत्मा गुहायानि दोस्यन्तः तमः कृतं वसति वीतशोको धातः प्रदादान् महिमानमीशं सप्त प्राणाः प्रभवन्ति सप्ताच्य सविदः सप्तजिह्वाः सप्त इमे लोका ये शरन्ति प्राणाः गुहाशयां निहिताः सप्त अतः समुद्राकरे यत्सर्वे सान्दन्ते सिन्धवः सर्वरूपाः अतश्च विश्वावोषधयो रसाश्च तेनेषु भूततिष्ठत्यन्तरात्मा वर्णान्माय सक्सेनान्मः पुनः पाद्याजं सर्पयामि वर्णान्माय सक्सेनतापासा गुणभारन्वियदन्ताम्बुं सर्पयामि सूर्यपुष्पृष्णां समर्पयामि शोभनार्थं क्षमाय पुनरागमनाय च
देवतापूजाञ्च करिष्ये। ओम सुजीवो हव्यां षण्णो निधत्तां दशोर्जत्तां स्वयं परिग्रीं तीं ताय नागराजमावाहयामि सहस्रशमावाहयामि शेषमावाहयामि अनन्तमावाहयामि। प्रसरदेवताभ्यो नमः। इदमासनम् इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाचमनं समर्पयामि सर्वोपचारार्थम् अक्षतान् समर्पयामि। हरि ओम। स्वस्ति नः मीतामश्विना भगः स्वस्ति देवेति नर्मः स्वस्ति पूषां सुरोदातनः स्वस्ति द्यावाः पृथिवी सुचेतनाः स्वस्तयेः वायुं बभ्रामहे सोमं स्वस्ति भुवनस्य स्पतिः बृहस्पतिं सर्वगणं स्वस्ते स्वस्ते आदित्यासो भवन्तनः विश्वेः देवानोः द्या स्वस्तेः वैश्वानरो वसुरज्ञः स्वस्तेः देवाः वन्त्रिभो स्वस्तेः स्वस्ति नः रुद्रः पात्वं वसः स्वस्ति मित्रावरुणा स्वस्ति वध्ये रेवती स्वस्ति इंद्रश्च अग्निश्च स्वस्ति नः इदेकति स्वस्ति बन्धा मनुचरेम सूर्या चन्द्रमसामिव पुनः घ्नता जानता संगमे महि स्वस्ते नन्तार्क्षमनिष्ठिनीं महद्भूतं वायुसं देवतानाम् असरघ्नमिन्द्रासकं समत्सो बृहद्यसो नाम बारुहेम अम्हों च माङ्गिरा सञ्जयं च स्वस्त्याः त्रयं मनसा दाक्षं प्रेतपानिशरणं प्रपद्ये स्वस्वं बाधे स्वभयन्नोऽस्तु शुभगं शुभम्।
शिवानस्संत परिदश्चन्ना माता पृथ्वी तोकसाता पूतहितनेन सौम्या कृणध्वं वृषणा होतैंसदे जातवेद भुवनस्त्रेत हिंसजनिषदेः अग्निमश्वत्थादहव्यवाग्ं समीगर्भार्जनेन्व्योमि अभूः घृतः पदीको घृतयोन्रग्नि गदैस्तमस्यान्नं गतः पुषस्वासुत भन्तगतं आयुः प्रजागम्रेमस्मासे सरस्वतेन मुनिस्वा दिवसे तपस्वा ब्रह्मज्ञानं ब्रह्मप्रसादश्रीमस्रच वेनावः सबुद्ध्यामासविष्टासश्चो नमः शिवः ब्रह्मणमावाहयामि प्रजातमावाहयामि पितामहमावाहयामि हिरण्यगर्भावाहयामि ब्रह्मस्येदमासनं सोमो धेनुकं सोमर्वन्तमासु सोमो वीरं कर्मणि दातु साधन्यं त्रिगं सभे मित्रश्रवणं यथा तस्मै सोमावाहयामि शाङ्गमावाहयामि इन्द्रमावाहयामि चन्द्रमावाहयामि सोमस्येदमासनं ब्रह्मन् प्रोक्षिष्यामि लोक्षयज्ञं देवतावध्यतन्नागसुभेजमानोऽस्तु सप्तर्षीणागं सुदां मित्रलगस्तत्रेमं यज्ञं यजमांशदेहि ओं प्रोक्ष सोमप्रोक्षिष्यामि प्रोक्षयज्ञं देवतावध्यतन्नागसुभेजमानोऽस्तु सप्तर्षीणागं सुदां मित्रलगस्तत्रेमं यज्ञं यजमांशदेहि ओं प्रोक्ष पवित्रेः स्त वैष्णव्येस्त अग्नेयेस्त वायुभूतेस्त विष्णोर्मनसा भूतेस्त यज्ञस्य पावनेस्तः परशरश पवित्रेः स्त वैष्णव्यो देवसवितपुसपना त्वच्छद्रेण पवित्रेण वसो सूर्यसरस्मेरापो देवीरग्रे भुवग्रे भुवग्रे यज्ञं नेताग्रे यज्ञपतिं दत्तश्मानिन्द्रोर्तूर्ययुजमिन्द्रनिध्वं तुतूर्ये प्रोक्षितास्ता विष्णवे नमः विष्णोस्तु पोसि वानस्पत्यो देवेभ्यः सन्दस्वा ब्रह्मण्णवः प्रणेष्यामि यजमानवादिमिस्वा प्रणयज्ञदेवतावध्यतन्नागस्य यजमानोऽस्तु सप्तर्षीणागं सदा मित्रलगस्तत्रिमं यज्ञं यजमांशदेहि ओं प्रणय सोमापः प्रणेष्यामि यजमानवातमिच्छा प्रणयज्ञं देवतावध्यतन्नागस्य यजमानोऽस्तु सप्तर्षीणागं सदा मित्रलगस्तत्रिमं यज्ञं यजमांशदेहि ओं प्रणय सोमः प्रणयतु सः प्रणयत्वापो देवी प्रणयाणि यज्ञं संसादयन्तना यदमन्देहि गतपुष्टावदागसास्वशं यजमानेन्यञ्चदेहि दक्षप्रद ब्राह्मण तीर्थेन प्रजातमावाहयामि ब्रह्माणमावाहयामि अग्निमावाहयं सोममावाहयमग्निमावाहयं सोममावाहयमग्नि सोममावाहयामि प्रजातिमावाहयं ब्रह्माणमावाहयं इन्द्रमावाहयं वसुनावाहयं मर्तमावाहयं रुद्रमावाहयामि अपोपस्पृश्य ओं श्री महाविष्णुमावाहयामि बृहस्पतिमावाहयं मित्रमावाहयं वरुणमावाहयं ऐतनावाहयं विष्णुमावाहयं भूषणमावाहयं कक्षमावाहयामि कक्षदेवोत्सवमावाहयामि उपासना यज्ञमावाहयामि यज्ञदेश्वान् देवानावाहयामि सर्वदेवानावाहयामि आज्यभागे प्रजापतिष्ठनपां इन्द्राष्टनपाग्नेष्टनपां सोमाष्टनपाग्नेष्टनपां सोमाष्टनपाग्निसोमाभ्यनुष्टनपामि प्रजापतिष्ठनपां ब्रह्मणेष्टनपां इन्द्राष्टनपां वसुभ्योष्टनपां मरुद्भ्योष्टनपां रुद्रेभ्योष्टनपामि अपोपस्पृश्य ओं श्री महाविष्णवेष्टनपां मित्राष्टनपां वरुणाष्टनपामि आदित्येभ्योष्टनपां मत्स्यभ्यानुष्टनपां पुष्णेष्टनपां कक्षाष्टनपामि कक्षदेवसोमाष्टनपामि उपासना यज्ञाष्टनपामि यज्ञदिष्वेभ्यो देवेभ्यो जुष्टनपामि सर्वदेवेभ्यो जुष्टनपामि आज्यं त्रिप्रतिश्रयामि चरं त्रिप्रतिश्रयामि अग्ने ज्योतिषि समितस्वाहा अमृतमस्वारणमसि अन्तर्तं रक्षान्तरधारातयः प्रतिष्ठारक्ष प्रतिष्ठारातयः चिक्पतिस्वाप्ना त्वच्छद्रेण पवित्रेण वसो सूर्यसरस्वती स्वाहा वाक्पतिस्वाप्ना त्वच्छद्रेण पवित्रेण वसो सूर्यसरस्वती स्वाहा देवस्त्वा सविताप्ना त्वच्छद्रेण पवित्रेण वसो सूर्यसरस्वती स्वाहा
అధ్యక్ష वरुणाय नमः वायुवे नमः कुबेराय नमः ईशानाय नमः ब्रह्मणे नमः सोमाय नमः अग्नेय नमः जातवेदसे नमः सहोदसे नमः विरप्रसे नमः पंक्तिरासे नमः विसर्पिणे नमः वैश्वानराय नमः अग्निपुरुषाय नमः ऐतेन मन्यस्वा नमतेन मन्यस्वा सरस्तेन मन्यस्वा देवसहित अप्रसवा षष्टिसहस्राः नितमक्षमुद्भदमानया अद्यत्मात्मा जातवेदस्ते नेतस्य वदेजयद्वदेजास्मान् प्रजया पशुब्रह्मोत्सेनान्नाद्येन समेधया अस्मिन् औपासनायुण्डे ब्रह्मन् संविद्धम् आधास्ते आधस्वा समेधे स्वाहा वायुव्यादाग्नेयान्तं प्रजापते स्वाहा नैत्यादेशानन्तम् इन्द्राय स्वाहा अग्नेः स्वाहा सोमाय स्वाहा अग्निशोमाभ्यः स्वाहा प्रजापते स्वाहा ब्रह्मणे स्वाहा इंद्राय स्वाहा वसुभ्यः स्वाहा मरुद्भ्यः स्वाहा रुद्रेभ्यः स्वाहा अपौपस्पृश्य ओम श्री महाविष्णवे स्वाहा बृहस्पते स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्यः स्वाहा अश्वभ्याग स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा कक्षदेवत सोमाय स्वाहा औपासनयज्ञाय स्वाहा यज्ञदेवेभ्यो देवेभ्यः स्वाहा सर्वदेवेभ्यः स्वाहा द्रव्याभिगार्य ओम भू स्वाहा ओम भो स्वाहा ओम सो स्वाहा ओम भूर्भुवस्व स्वाहा ऐते नमगस्थाः नमते नमगस्थाः सरस्ते नमगस्थाः देवसवितः प्रासावीः ओम भूहतिवरोत्योष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्म अंगम आकार होम अन्ते सर्वन्तरिप्रियात ड्यूनात्तप्रास्थात्मतो वैष्णुं होषे ऐतेन मन्यस्वा नमतेन मन्यस्वा सरस्तेन मन्यस्वा देवसवितः प्रसवा ओम मतो देवाः मन्त्रतो विष्णुचक्रमे पृथिव्या सप्तधां विस्वाहा इदं विष्णुचक्रमे त्रेधान देवदं समूढमस्वागं श्रेय स्वाहा त्रीणि पदाब्जक्रमे विष्णुगोपादाभ्यः अतो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि विश्लेतोः वृदानि विश्वसि इन्द्रस्य सखा स्वाहा तद्विष्णोः परमं पदं सदा प्रसन् सूर्यः दिवि वचक्षरादग् स्वाहा तद्विप्रासो पुण्यवोजार्ध्रवागं तत्सविन्दते विष्णोर्जत्रं पदग् स्वाहा ओम भू स्वाहा ओम भो स्वाहा ओम सो स्वाहा ओम भूर्भो स्व स्वाहा ऐते नमगस्थाः नमते नमगस्थाः सरस्ते नमगस्थाः देवसवितः प्रासावीः సంతోషించితివి నిన్ను చల్లగా పెండాడితివి సంతోషించితివి నిన్ను చల్లగా పెండాడితివి ఇంతటి వాడవైతివి ఏమనే
तस्मात्तादिकं कर्मणिखिलं येन सूत्रदं तस्मै समस्तवेदार्थविदे विघ्नसे नमः ऋतुस्मृतिर्दे पूर्णं शास्त्रकल्लोलसङ्कुलं विष्णुभक्तिरकं शुद्धं वन्दे श्रीविघ्नोर्णवम् अथ भगवतो महापुरुषस्य श्रीवदादिनारायणस्य अचिन्त्यापुरुषशक्त्या भ्रियमाणस्य महाजलौघस्य मध्ये परिभ्रमणानाम् अनेककोटिब्रह्माण्डानां जगतमे पृथिव्यप्तेजो वायुवाकाशाहङ्कारमदव्यक्ताख्या सप्ताभरणीरावृते अस्मिन् महतिब्रह्माण्डे आधारहिक्तश्रीवराह कुर्मानन्दाष्टदिग्गजोपरि प्रतिष्ठितानाम् अतल वितल सतल नितल प्रतल महातल सातल तलातल सप्तपातालाख्य सप्तलोकानां ऊर्ध्वभागे भूलोक भोर्लोक स्वर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षड्लोकानां अधोभागे महानारायमाणस्यामणिराजस्य शेषस्य सहस्रफणामणिमण्डलमण्डिते ऐरावत पुण्डरीकवामन कुमुदाञ्जन पुष्पदन्तसार्वभौम सुप्रतीकाख्य अष्टदिग्दण्डसुण्डादण्डोत्तम्बिते अमरावती तेजोवती संयमनी रक्षोवती सिन्धुमती गन्धवत्यरगावती यशोवती इति अष्टदेवभ्री विराजिते इन्द्राग्नेयमुनिरुत्यवर्णवायुकुबेरीशानाख्य अष्टलोकपालकपरिपालिते लोकालोकचलवलयिते लवणेक्षुश्रासर्पितधिक्षीरशुद्धोदकाख्य सप्तान्नोपरिवृते जम्बूप्लक्षक्कुचक्रविंशत्सागसान्मलिपुष्कराकाख्य सप्तद्वीपद्वैपते माहेन्द्रमलय सह्यदृक्तमदृक्तमद्विन्द्यपर्यात्राख्य सप्तकुलपर्वतविराजिते भारत किंपुरुषहारीलावृतभद्राश्वकेतुकमालकरमणक कुर्वर्षाख्य नववर्षाणां मध्ये भरतवर्षे महासरोवराकार पञ्चाशत्कोटियोजन विस्तीर्ण भूमण्डले लक्षयोजन विस्तीर्ण जम्बूद्वीपे दण्डकारण्ये प्रजापति क्षेत्रे कर्मभूमौ अवंति कुरुक्षेत्रादि समभूमध्यरेखायाः पूर्वदिग्भागे श्री आदिवराह क्षेत्रे मम अनेक जन्मसु हे जन्मनि च यतक्षणपर्यन्तं बाल्ययौवनगोमारवार्धिकेषु रहस्य प्रकाशे च आवृत्त अनावृत्त महापातकादि समस्त दुरितक्षयार्थं दशपूर्वेषां दशापरेषां मत्वंस्यानां मातृवंस्यानां सर्वेषां पितॄणां कुम्भीभागलोहितदामासङ्घातपकालसूत्रादि विदेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य तिरैश्वरमण्डलपर्यन्तं कृतराशेर्वत्सहस्रावसाने एकीकृतवर्षक्रमेण सर्वराष्ट्रपकर्षणसंहितकाले श्रीहरिलोके निवासिद्ध्यर्थं त्रिगुणीकृताग्निष्टोमद्राप्ताप्तोर्जाम शान्तवनवाजपेयपौण्डरीकाश्वमेधादि शतकृतपुण्यफलावाप्त्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सारूप्य सामीप्य सायुज्य चतुर्विधमोक्षफलसिद्ध्यर्थं परव्योः अन्तर्याम्यर्चावतारस्वरूपरुणैः भृग्वादिभिर्मन्वादिभिर्दिव्यवशिष्टादिभित्तग्रह कन्यादानकल्पोक्त कन्यादानमहादानं करिष्ये। अस्य श्रीमदादि नारायणस्य अनेककोटिब्रह्माण्डनायकस्य अनन्तकल्याण गणगाम्भीर्यस्य दिव्यमङ्गलविग्रहस्य शङ्खचक्रगदापद्माङ्कित कोटिसूर्यप्रकाशकस्य श्रीमतो वैकुण्ठनायकस्य श्रीमद्वैखानस अगमोक्तप्रकारेण आङ्गिर्द बृहस्पत्य भारद्वाज त्रयार्षय प्ररान्वित भारद्वाज गोत्रोद्भवस्य परव्यूह अन्तर्यामि अर्चावताररूपस्य श्रीमहाविष्णोः परब्रह्मणोर्नप्त्रीम् आङ्गिर्द बृहस्पत्य भारद्वाज त्रयार्षय प्ररान्वित भारद्वाज गोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृति स्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयकर्मणो ख्यातिवशात् उत्पत्तिस्थितिलय कारणभूतस्य श्रीमहाविष्णोः परवासुदेवशर्मणः पौत्राय आङ्गिरस बृहस्पत्य भारद्वाज त्रयार्षे प्रवरान्वित भारद्वाज गोत्रोद्भवस्य समस्त देवतागण निकुट मकुट मणिगण विजृम्भित पादारविन्दस्य श्रीमहाविष्णोः आदिनारायणशर्मणः पुत्राय आङ्गिरस बृहस्पत्य भारद्वाज त्रयार्षे प्रवरान्वित भारद्वाज गोत्रोद्भवाय भक्तलोक परिपालनाय किरीटहार केयूर दिव्याभरणभूषिताय कौस्तुभालङ्कृताय दिव्यपीताम्बरधराय निजावताराय स्वर्णगरुडवाहनारूढाय अचिन्त्यदिव्याद्भुत नित्ययौवन स्वाभावलावण्य तेजो रत्नाकराय अखिल शाखाध्यायिनो श्रवण नक्षत्रे मकर रासु जाताय श्री श्रीनिवास स्वामी
పరబ్రహ్మణే వరాయ. ఋగ్యజస్సామధర్వణ సకల వేదాధ్యాయిని భార్గవచ్చవన అప్నువాన ఔరువ వైదుల పంచార్షే ప్రరాన్విత భార్గవసగోత్రోద్భవీం సర్వాలంకారవతీం సురాంగణ సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః వక్షస్థల నివాసినీం అనంతగుణాత్మికాం భృగో సంకల్పదనయాం భార్గవీం ఉత్తర ఫల్గుని నక్షత్రే కన్యారాసు జాతాయాం శ్రీ శ్రీదేవి నామ్నీం ఇమాం కన్యాం ऋणीद्वमे दास्यामि. ऋग्यजुस्सामधर्वण सकल वेदाध्यायिनीं काश्यप आवत्सारणैध्रुव त्रयार्षे प्ररान्वित काश्यपसगोत्रोद्भवीं सर्वालङ्कारवतीं सुराङ्गना संसेवित पादारविन्दां श्री महाविष्णोः वक्षस्थलनिवासिनीं अनन्तगुणात्मिकां कश्यप प्रजापतेः सङ्कल्पतनयां काश्यपीं रेवती नक्षत्रे मीनरासो जातायां श्री भूदेवी नाम्नीं इमां कन्यां ऋणीद्वमे दास्यामि. कन्यां कनकसम्पन्नां कनकाभरणैर्दां दास्यां विष्णवे तुभ्यं ब्रह्मलोकं जिगीर्षया सालङ्कृतां मां साध्वीं सुशीलाय सुमेधसे प्रेतोऽहं प्रयच्छामि सर्वकाम्यार्थसिद्धये विश्वम्भरा विश्वरूपा सद्गुण्य सर्वदेवताः कन्यां प्रदास्यामि प्रीणातु कमलापतिः. कन्यादानसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु.
तंत्रयो वेद अन्वसृज्यन्त तान् हस्ते कुरुत अथा सीता सावित्री सुमंगलीर्यं वधूरिभागं समेतस्यत सौभाग्यमत्वै दत्त्वा जादास्तं विपरेतना श्रिये जातः श्रियाणिर्याय श्रियं वजोचरद्रिभ्यो ददाति श्रियं वसादामृतत्तमायन् भवन्ति सत्या समिधां दद्रौः माङ्गल्यं तन्तुनानेन लोकरक्षणहेतवे कण्ठे बध्नामि सुभगे रक्षत्वं भुवनत्रयं श्रीदेव्यै नमः माङ्गल्यधारणसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु प्रजापतिस्त्वमुखं राजानमसृजत तन्त्रयो वेद अन्वसृज्यन्त तान् हस्ते कुरुत अथा सीता सावित्री सुमङ्गलीर्यं वधूरिभागं समेतपश्यत सौभाग्यमत्वै दत्त्वा जादास्तं विपरेतना मेधिनी देवी वसुन्धरा स्यादुदा देवी वासवीः ब्रह्मवर्चसः पितॄणां श्रोत्रं चक्षुर्मणः भूदेव्यै नमः माङ्गल्यधारणसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక ఇతరుల వేడుకొంటేనేమి గలదు అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక ఇతరుల వేడుకొంటేనేమి గలదు అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక మోదముతో నొకమాని మొదల బోసిన నీరు పాదుకొని కొనకెక్కి ఫలించుగాక మోదముతో నొకమాని మొదల పోసిన నీరు పాదుకొని కొనకెక్కి ఫలించుగాక ఆది మూలమగు హరి ఆతుమ సేవించక ఆది మూలమగు హరి ఆతుమ సేవించక ఏ దైవములగన్నానేమి సెలవు అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక ఇతరుల వేడుకొంటేనేమి గలదు అతడు లక్ష్మీ ఓం భూహద్విరోజ్ఞష్టాయామస్యాం శ్రీనివాసస్వామినః వైవాహికర్మాంగం ప్రధానమం భవిష్యే ఐదేర్మణ్యస్వ అనుమదేర్మణ్యస్వ సరస్తేర్మణ్యస్వ దేవసవితః ప్రసవ అగ్నిరేత ప్రథమో దేవతానాగం సోహ సప్రజామంచతముత్తభాషాత్ తదేకం రాజావరుణమునిదాంధేగ్స్త్రీవత్రహన్నరోధాత్ స్వాహా ఇమామగ్నిస్త్రాయతాంగారభత్య ప్రజామంచతముత్తభాషాత్ తదేకం రాజావరుణమునిదాంధేగ్స్త్రీవత్రహన్నరోధాత్ స్వాహా इमे वर्णसुदीयमुद्वामुड्या त्वां वस्राजगे स्वाहा तत्त्वाजां ब्रह्मणा वदमानस्ताशाः तेजमानो विर्भिः अहेडमानवर्णयः बोधर्षं समान आयु प्रमोषि स्वाहा तन्नोऽग्निवर्णस्य द्वान् देवस्य डभयासिष्ठाः यजुष्ठो वर्णितमस्सो जानो विश्वाद्वेषागं सुप्रमुत्य स्वाहा तत्त्वन्नोऽग्ने मो भवति नेदिस्वास्यावसो व्यष्टौ अवयक्षणवर्णगमराणो विहिमृडिं सो नेधि स्वाहा त्वमग्ने अयास्यासन्मनसायतः अयासन् हव्यमूचे यानो देहि वेजक स्वाहा
ఓం భూస్వాహ ఓం భూస్వాహ ఓం స్వస్వాహ ఓం భూర్భువస్వస్వాహ అయితేన ముఖస్థాః హనుమతేన ముఖస్థాః సరస్తేన ముఖస్థాః దేవసవిత అప్రాసావీః ఓం భూర్తివిరోక్తిమిష్టాయాం శ్రీనివాసస్వామినः వైవాహికోత్సకర్మాంగం లాజహోమం హోష్యే అయితేన మన్యస్వ హనుమతేన మన్యస్వ సరస్తేన మన్యస్వ దేవసవిత ప్రసవ ఇమాం లాజాంతి ఆర్జవం విగార్య ఇమాం లాజానాపామి సమృద్ధికరణాన్ మమ తుభ్యంత సంవరణాం సదగ్నిరణమన్యతాం యన్నార్యబబ్రోదే అగ్నౌ లాజానవపంతి దీర్ఘాయురస్తరే పతిరేధంతాం జ్ఞాతయో మమ స్వాహ ఉదాయుషా స్వాయుషోదోహదేనాగంభ్రేణోత్పర్జన్యస్య సుష్మేణోదస్థామృతాగం అను విశ్వావదత్వయావ్యం ధారావధన్యాయవ అతిగాహే మహేతుషః ఇమాం లాజానవపామి సమృద్ధికరణాన్ మమ తుభ్యంత సంవరణాం సదగ్నిరణమన్యతాం యన్నార్యబబ్రూతే అగ్నౌ లాజానవపంతి దీర్ఘాయురస్తరే పతిరేధంతాం జ్ఞాతయో మమ స్వాహ ఉదాయుషా స్వాయుషోదోహదేనాగంభ్రేణోత్పర్జన్యస్య సుష్మేణోదస్థామృతాగం అను విశ్వావదత్వయావ్యం ధారావధన్యాయవ అతిగాహే మహేతుషః ఇమాం లాజానవపామి సమృద్ధికరణాన్ మమ తుభ్యంత సంవరణాం సదగ్నిరణమన్యతాం యన్నార్యబబ్రూతే అగ్నౌ లాజానవపంతి దీర్ఘాయురస్తరే పతిరేధంతాం జ్ఞాతయో మమ స్వాహ ఉదాయుషా స్వాయుషోదోహదేనాగంభ్రేణోత్పర్జన్యస్య సుష్మేణోదస్థామృతాగం అను విశ్వావదత్వయావ్యం ధారావధన్యాయవ అతిగాహే మహేతుషః ఓం భూస్వాహ ఓం భూస్వాహ ఓం స్వస్వాహ ఓం భూర్భువస్వస్వాహ అయితేన ముఖస్థాః హనుమతేన ముఖస్థాః సరస్తేన ముఖస్థాః దేవసవిత ప్రాసావీః ఓం భూతివిరోక్తిమిష్టాయాం శ్రీనివాసస్వామినः వైవాహికోత్సకర్మాంగం లాభమాంతే సర్వమర్యాదన్నాత్ ప్రాస్తాత్మతో దేవాది వైష్ణవం హోష్యే అయితేన మన్యస్వ హనుమతేన మన్యస్వ సరస్తేన మన్యస్వ దేవతప్రసవ అతో దేవాः వందనతో విష్ణుచక్రమే పృథివ్యా సుప్తసాం విశ్వాః ఇదం విష్ణుచక్రమే త్రేధానదేవతం సమూఢమస్వాం శ్రేయ స్వాహ త్రీణి పదాచక్రమే విష్ణుగోపాదాభ్యः ततो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि पश्येतोः वृतानि पश्यसि इन्द्रस्य च सखा स्वाहा तद्विष्णोः परमं पदं सदा संस्वर्यः दिवि वचक्षरादग् स्वाहा तद्विप्रासो पुण्यवोजार्ध्रवागं दत्समिदते विष्णोर्जत्रं पदग् स्वाहा ओं भूस्वाहा ओं भूस्वाहा ओं स्वस्वाहा ओं भूर्भुवस्वस्वाहा ऐतेन मुखस्थाः हनुमतेन मुखस्थाः सरस्तेन मुखस्थाः देवसवितप्रासावीः ओं भूतिविरोक्तिमिष्टायां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्मांगं कर्म साफलतं पृष्ठा तंत्रं करिष्ये ऐतेन मन्यस्व हनुमतेन मन्यस्व सरस्तेन मन्यस्व देवसवितप्रसव यतस्य कर्मणोऽतिरिक्तं विद्यानो महाकर्मज्ञष्टार्थं करोतु स्वाहा अग्नेः षष्ठगते स्वतावतावदेनां कामानां समुद्रत्रे स्वाहा अग्नेः स्वाहा अग्नेनादाय स्वाहा अग्नेन्वदे स्वाहा प्रजापते स्वाहा इंद्राय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा सर्वाभ्यो दुदाभ्यः स्वाहा सर्वत्रैवादिष्टं सर्वत्रैवानाष्टं देवतमस्मै स्वाहा अग्नेः षष्ठगते स्वाहा वास्तुपते नमः वास्तुपते स्वाहा यन्मात्मनः इन्दाभूदग्निस्तत्तनरः जातवेदावचक्षे स्वाहा पुनरग्निश्चक्षुरात्रेन्द्र बृहस्पति पुनर्वैश्वाज्वं जक्षात्मुक्षो स्वाहा इष्टेभ्यः स्वाहा वशिष्ठेभ्यः स्वाहा भेषन्दृष्टे स्वाहा निष्कृत्यै स्वाहा द्यौराध्यै स्वाहा देवीभ्यः स्वाहा तनूभ्यः स्वाहा वृद्ध्यै स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा आश्रायतमत्याश्रायतं षट्करमतिनोक्तं यज्ञे अतिरिक्तं कर्मणो यच्छेन्नमग्नः परमान् प्रतीतकल्पयन् स्वाहा देवान् स्वाहा यथोऽस्य धीमहि स्वाहा समिधस्य तेजोस्य तेजोमयधे स्वाहा यमस्य धीमे मृत्योर्मे बाहि स्वाहा सूर्यस्य धीमे चक्षुर्मे बाहि स्वाहा सोमस्य धीमे चित्तमे बाहि स्वाहा वायोर्धीमे प्राणान्मे बाहि स्वाहा ब्रह्मणो धीमे बुद्धिमे बाहि स्वाहा सप्तते अग्ने समिध सप्तैः सप्तश सप्ताम प्रियाणि सप्तहोत्रा सप्तात्वान्ति सप्तयो निरावरण स्वागतेन स्वाहा अग्निर्भुक्तं वेदिर्भुक्तं देवर्भुक्तं पदे भुक्तं ओषधवनस्पतिं दर्भाश्रेष्ठे भुक्तं अग्निजीर्णं वेदिजीर्णं देवजीर्णं पृथिवीजीर्णं ओषधवनस्पतिं दर्भाश्रेष्ठे जीर्णं स्वाहा समन्तां भविष्यावतेन समादित्यैर्वसुभिस्सम्मरुद्भिः समिन्द्रेण विश्वेभिर्देवेभिरन्तां दिव्यं नभो गच्छति यत् स्वाहा
सप्ततेऽग्ने समितः सप्तैफा सप्तर्षयः सप्तधाम प्रियाणि सप्तहोत्राः सप्तधात्वा इन्द्रिय सप्तयोनिरावृणस्वायुते स्वाहा अग्निस्त्रिपिदो वेदस्त्रिपिदो देवस्त्रिपिदो देवस्त्रिपिदो ब्रह्माद्यास्त्रिप्यन्ताम् ओषधि वनस्पतिं निर्वाचितां दक्षप्रदा महाप्रदा महासाक्षीमस्तत्रिप्यन्ताम् अयतेनमुग्रस्ताः नमतेनमुग्रस्ताः सरतेनमुग्रस्ताः प्रासाभिः पवित्रं से पवित्रं मे भूयात् उत्तरतो विष्णोस्तनमसि सर्वान् समूह्य ग्रन्थिं विसृज्य अद्भिः प्रोक्ष्य आप्यायन्त्वामिति जुहोति आप्यायन्त्वामापवोषधयो मृदां प्रषदयश्च दिवं गच्छततो नोरुष्टिमेरे स्वाहा शुद्ध्यन्तां देवसदनं भूतस्माते लभते नित्यकं सर्वयज्ञकृतं भवेत् अग्निमारुतयोद्धूतिः आदित्यः सोमो नमः त्र्यायुषं जमदग्नेः कश्यपस्य त्र्यायुषं त्रद्देवानां त्र्यायुषं तन्मे अस्तु त्र्यायुषम् दीर्घायुत्वाय बलाय शताय सदञ्च वर्तसे त्र्यायुषम् दीर्घायुत्वाय बलाय शताय सदञ्च वर्तसे त्र्यायुषम् आपोहिष्ठामयो भोस्थानमूर्जेदादना महेरणाय चक्षुषे योपशब्दमोर्दस्तबाधेन उदतीरिव मात्रः प्रत्येज्ञे तेजस्विनाहं तेजस्वी भूयासं प्रत्येज्ञे वर्चसि हरस्ते भूयासं मयि मेधां मयि प्रजां मयि मनसा पुनातु कायेन वाचा मनसेन्द्रियैर्वा करोमि सकलं नारायणाय समर्पयामि ब्रह्मणे नमः सोमाय अग्निम् आदित्यं सर्वं श्रीभूनीलासमे श्रीनिवासार्पणमस्तु।
తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. సిగ్గుబడి పెండ్లి కూతురు, పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పెట్టనే పెద్ద తురుము పెండ్లి కూతురు, నేడే పెట్టడు చీరలు గట్టే పెండ్లి కూతురు. పెట్టనే పెద్ద తురుము పెండ్లి కూతురు, నేడే పెట్టడు చీరలు గట్టే పెండ్లి కూతురు. గట్టిగా వెంకటపతి కౌగిటను, గట్టిగా వెంకటపతి కౌగిటను, వడివెట్టిన నిధానమైన పెండ్లి కూతురు. గట్టిగా వెంకటపతి కౌగిటను, వడివెట్టిన నిధానమైన పెండ్లి विना वेङ्कटेशं ननाथो ननाथः, सदा वेङ्कटेशं स्मरामि स्मरामि. हरे वेङ्कटेश प्रसीद प्रसीद, प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ.